సత్యధర్మదర్శనం ప్రేక్షకులకి శుభస్వాగతం దివ నమస్తుభ్యం ప్రసీద మమ భాస్కరా दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तुती सप्तास्वरदमारुडं प्रच्छन्दं कस्य पात्मजं श्वेतपद्मदरं देवं तं सूर्यं प्रणमाम्यहम् लोहितं रदमारूढं सर्वलोकपितामहं महापापहरं देवं तं सूर्यं प्रणमाम्यहं त्रैगुण्यं च महासूरं ब्रह्मविष्णुमहेश्वरम् महापापहरं देवं तं सूर्यं प्रणमाम्यहं बृंहितं तेजसं पुञ्जं वायुराकेशमेव च प्रभुस्तं सर्वलोकानां तं सूर्यं प्रणमाम्यहम् कन्दूकपुष्पसङ्कासंहारकुण्डलभूषितम् एकचक्रधरं देवं तं सूर्यं प्रणमाम्यहम् तं सूर्यं लोककर्तारं महातेजः प्रदीपनम् महापापहरं देवं तं सूर्यं प्रणमाम्यहम् हि विष्णुं जगतां नादां ज्ञानविज्ञानमोक्षदम् महापापहरं देवं तं सूर्यं प्रणमाम्यहं सूर्याष्टकं पठनित्यं गृहपीडाप्रणाशनं हपुत्र लभुते पुत्रं दरिद्रोधनवान् भवे सप्त जिन्म भवद्रोगे जिन्म जिन्म दुःखतः फीशैलमधुमांसानि ये तजं तिरवेर्दिनि नाभदिशोकदारिद्रं सूर्यलोकं सा